इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सागर पोखरेलः। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना हरितध्वज प्रदर्शनपूर्वकं 100तमं किसान रेल नामकं कृष्योत्पादनाभिवर्धकं सेवाम् उद्घाटितम्। श्रीमोदिना देशस्य प्रथमं चालकरहित मेट्रोयानं देशाय समर्पितम्। अद्य भारतेन तटक्षेत्रीय सुरक्षायै राष्ट्रियाभियानम् अभिलक्ष्य स्वीये समग्रेऽपि समुद्रतटे 8 नीलध्वजाः उत्तोलिताः। देशे कोरोना महामार्याः सूच्यौषधिप्रदानस्य अभ्यासः प्रारब्धः। अस्य प्रथमचरणे आन्ध्रप्रदेश, गुजरात, पञ्जाब, असम राज्येषु दिनद्वयस्य अभ्यासकार्यक्रमः समारब्धः। भारते कोरोना महामारीतः स्वस्थीभूतानां जनानां प्रतिशतता सम्प्रति प्रवर्ध्य 95.83 परिमिता संजाता। अपि च मेलबर्न क्रिकेट स्पर्धायाः द्वितीय पञ्चदिवसीय क्रीडायाः तृतीय दिवसे भारतं सुदृढस्थितौ अस्ति। कोरोना महामारीं विरुध्य राष्ट्रम् ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य सङ्कल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। वार्ताः विशदीकृत्य। अद्य प्रधानमन्त्रिणा 100तमं कृषिरेलयानं हरितध्वज प्रदर्शनपूर्वकम् अग्रसारितम्। आभासीय स्व उद्बोधने मोदिना उक्तं यत् किसान रेल सेवा इत्याख्या रेलमार्गीय सेवा कृषकाणाम् आयाभिवर्धिका अस्ति। कृषिक्षेत्रसम्बद्धाम् अर्थव्यवस्थां परिवर्तनपथि नेष्यति इयं रेलसेवा। सेवेयं सर्वकारस्य कृषकान् प्रति प्रतिबद्धतां प्रदर्शयति इत्यपि श्रीमोदिना निगदितम्। प्रधानमन्त्रिणा निगदितं यत् द्रुतगत्या भूयमानं नगरीकरणं संकटरूपेण नैव अपित् अवसररूपेण द्रष्टव्यम्। अवसरोऽयं राष्ट्रस्य आधारभूत संरचनायै जनानां सुगमजीवनयापनार्थं च मञ्चम् उपस्थापयति। श्रीमोदिना अद्य देहली मेट्रो इत्याख्यस्य यातायातसाधनस्य नीलातिरिक्तवर्णीयस्य मेट्रोयानस्य चालकरहितं यानं समुद्घाटयन् आभासीय कार्यक्रमे उक्तं यत् सर्वकारः सम्भावित आवश्यकतानुसारि नागरीय आधारभूत संरचनायै प्रतिबद्धः अस्ति। प्रधानमन्त्रिणा अग्रे प्रोक्तं यत् सर्वकारः स्थानीय आवश्यकतानां स्थानीयानाम् उत्पादानां च उच्चस्तरीय निर्माणाय प्रोत्साहयितुं मेक इन इण्डिया इत्युद्घोषस्य च विस्तारार्थं बलं ददाति। तेन अग्रे उक्तं यत् यत्र 14-20तमे वर्षे आराष्ट्रे 5 नगरेषु एव मेट्रोयानस्य व्यवस्था आसीत्, परं सम्प्रति 18 नगरेषु व्यवस्थेयं चलायमाना अस्ति। अद्य भारतेन तटक्षेत्रीय सुरक्षायै राष्ट्रिय अभियानम् अभिलक्ष्य स्वीये समग्रेऽपि समुद्रतटे 8 नीलध्वजाः उत्तोलिताः। इदम् आलक्ष्य पर्यावरणमन्त्रिणा प्रकाशजावडेकरेण प्रोक्तं यत् भारतेन स्वीये प्रथमे एव प्रयासे सम्पूर्णमपि 8 समुद्रक्षेत्रेभ्यः ब्लू फ्लैग सर्टिफिकेशन इति उपाधिः प्राप्तः। विषयेऽस्मिन् विश्वस्य प्रथमो देशः अभवत्। अमुना दृश्यश्रव्यप्रणाल्या ध्वजाः उत्तोलिताः। देशे कोरोना महामार्याः सूच्यौषधिप्रदानस्य अभ्यासः प्रारब्धः। अस्य प्रथमचरणे आन्ध्रप्रदेश, गुजरात, पञ्जाब, असम राज्येषु दिनद्वयस्य अभ्यासकार्यक्रमः अद्य समारब्धः। अस्य अभ्यासस्य उद्देश्यं सम्भावितसंकटान् विज्ञाय योजनां च परिष्कृत्य सूच्यौषधिप्रदानप्रक्रियां निर्बाधगत्याम् अग्रे नयनं वर्तते। अस्य अभ्यासस्य सूचना नवदिल्लीस्थ सफदरगंज चिकित्सालयस्य चिकित्सकेन नीरज गुप्ता इत्याख्येन प्रदत्ता। सहैव अमुना जनेभ्यः कोरोना संक्रमण विरुध्य
सुरक्षासाधनानि सुरक्षोपकरणानि च धर्तुम् आग्रहः कृतः। भवत्यश्च संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः शृण्वन्ति। देशे कोरोना महामारीतः स्वस्थीभूतानां संख्या प्रवर्ध्य 95.83 परिमिता संजाता। स्वास्थ्य मन्त्रालयेन प्रोक्तं यत् विगतास् 24 होरास् महारोगात् अस्मात् 21 सहस्राधिका जना मुक्तिम् आप्तवन्तः। तत्रैव 20 सहस्रप्राया जना संक्रमिता। 79 200 जना संक्रमणेन अनेन कालकवलिता संजाता। सम्प्रति कोरोना महामार्या मृत्युमानं 1.45% वर्तते। ब्रिटेनदेशस्य दक्षिणक्षेत्रीयाणां चिकित्सालयानां वक्तव्यमस्ति यत् निदानेच्छूनां जनानां सम्मर्देन चिकित्साव्यवस्थादातारः भारम् अनुभवन्तः सन्ति। दिवसोऽयं बॉक्सिंग डे इत्याख्येन सुप्रसिद्धः दिवसः रोगीवाहनानां व्यस्ततादृष्ट्या सर्वातिव्यस्तः आसीत्। प्रायशः 8,000 यावत् सन्देशाः आदिनं लण्डननगरीयाः चिकित्सासहायकाः लभन्तः सन्ति। अद्य ब्रिटेनदेशे 3,30,000 नूतनप्रकरणानि 16,300 जनाश्च कालकवलिताः जाता। प्रधानमन्त्रिणा नरेन्द्रमोदिना प्राक्तन भाजपा दलनेतुः स्वर्गीय श्री अरुणजेटली वर्यः स्मरन् स्वट्वीट सन्देशे निगदितं यत् जेटलीवर्यः प्रसन्नवदनः प्रतिभासम्पन्नः सुप्रसिद्धविधिवेत्ता आसीत्। सर्वाणि मित्राणि तस्य न्यूनतां नैरन्तर्येण अनुभवन्ति। 68तमे जन्मजयन्त्यावसरे जेटलीवर्यम् अनुस्मरन् गृहमन्त्रिणा अमितशाहेन भणितं यत् सः उत्तमः सांसदः विभिन्नेष् विषयेष् कृताधिकारश्च आसीत्। फिरोजशाह कोटलाभिधानेन सुप्रसिद्धस्य क्रिकेट क्रीडांगणस्य पुनर्नामाकरणं अरुणजेटली स्टेडियम इति कृतम्। क्रीडांगणेऽस्मिन् श्रीजेटलीवर्यस्य प्रतिमायाः अनावरणावसरे भाषमाणः आसीत् गृहमन्त्री अमितशाहः। प्रधानमन्त्री नरेन्द्रमोदी श्वः 11 वादने दृश्यश्रव्यप्रणाल्या देशस्य पूर्वीभागेन सह सम्पर्काय समर्पितां EDFC इत्याख्यां सेवां समुद्घाटयिष्यति। 51,300 किलोमीटरात्मकं नवभूपुरस्य EDFC इत्यस्य नवखुर्जा मण्डलोऽयं उत्तरप्रदेशे अस्ति। 5,500 अधिकमूल्यै निर्मितेयं सेवा फिरोजाबाद इटावा अलीगढ़ादिभ्यः मण्डलेभ्यः व्यवसाय संवर्धनाय महतीं भूमिकां निर्वक्ष्यति। भारत ऑस्ट्रेलिया देशयोर्मध्ये प्रवर्तमानायाः 5 दिवसीय क्रिकेट क्रीडायाः तृतीय दिवसे ऑस्ट्रेलिया दलं द्वितीयपाल्यां 6 धावकानां पातनानन्तरं 33+100 धावनांकान् अर्जितवत्। अत्र प्रथमपाल्याम् ऑस्ट्रेलियादेशः 25 धावनांकान् समर्जितवान्। भारतेन च स्वदलनायकः अजिंक्य रहाणे शतकीयशोभनया क्रीडया 26 धावनांकैः आशास्पदं स्थानं लब्धमस्ति। वार्तायाः अन्ते पुनरेकवारं मुख्यवार्ताः। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना हरितध्वज प्रदर्शनपूर्वकं 100तमं किसान रेल नामकं कृष्योत्पादनाभिवर्धकं सेवाम् उद्घाटितम्। श्रीमोदिना देशस्य प्रथमं चालकरहित मेट्रोयानं राष्ट्राय समर्पितम्। अद्य भारतेन तटक्षेत्रीय सुरक्षायै राष्ट्रियाभियानम् अभिलक्ष्य स्वीये समग्रेऽपि समुद्रतटे 8 नीलध्वजाः उत्तोलिताः। कोरोना महामार्याः सूच्यौषधिप्रदानस्य अभ्यासः प्रारब्धः। अस्य प्रथमचरणे आन्ध्रप्रदेश, गुजरात, पंजाब, असम राज्येष् दिनद्वयस्य अभ्यासकार्यक्रमः समारब्धः इति वार्ताः।